सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। अब्दुल् कलां महोदयः यदा राष्ट्रपतिः आसीत् तदा तेन एकस्मिन् समारम्भे अध्यक्षस्थानं वोढव्यम् आसीत्। तस्य भाषणस्य अनुवादकः गुरुराजकरजगिवर्यः। समारम्भसमये आरक्षकभटैः अनुगम्यमानः कलाममहोदयः सभां प्राविशत्। किञ्चिदनन्तरं गुरुराजकरजगिः अपि सभां प्रवेष्टुम् उद्यतः। तदवसरे सभायाम् उपविष्टानां मध्ये रुदतीं पितृभ्यां सान्त्व्यमानां लघुबालिकां काञ्चित् दृष्टवान् गुरुराजः। सः तौ पितरौ पृष्टवान्, किमर्थं रोदनमस्याः इति। तौ लज्जाम् अनुभवन्तौ उक्तवन्तौ, महोदय, कलाममहोदयेन सह सम्भाषणं करणीयम् इति एतस्याः इच्छा। वयं तु अतीव सामान्याः। अस्मादृशैः एतद्विषये किं वा कर्तुं शक्यत इति। सर्वं श्रुत्वा गुरुराजमहोदयः गत्वा सभामञ्चे उपविष्टवान्। अध्यक्षभाषणस्य समाप्तेः अनन्तरं सः कलाममहोदयम् अवदत्, भवता सह सम्भाषणं करणीयम् इति इच्छया रुदती अस्ति तत्र काचित् बालिका इति। अनुक्षणं कलाममहोदयः एवम् इति वदनेव पृष्ठतः स्थितम् एकम् आरक्षकम् आहूय आदिष्टवान्, गत्वा तां बालिकाम् आनय इति। आरक्षकः तत्र गत्वा पुत्तलिकाम् इव बालिकाम् उन्नीय आगत्य कलाममहोदयाय दत्तवान्। कलाममहोदयः ताम् अङ्के उपावेश्य नाम इत्यादिकं पृष्ट्वा उत्पीठिकायां स्थापितानि खाद्यानि किञ्चित् तस्याः हस्ते संस्थाप्य एकस्मिन् कागदे स्वस्य हस्ताङ्कनं कृत्वा तदपि तस्यै दत्वा तां पित्रोः समीपं प्रेषितवान्। गुरुराजमहोदयः अनेके सभासदः च एतद् दृष्ट्वा मूकविस्मिताः जाताः। आगमनसमये गुरुराजः बालिकायाः पितुः समीपं गत्वा अवदत्, अत्र बहवः दूरदर्शनमाध्यमीयाः, दृश्यप्रसारकाः, चित्रग्राहकाः च आगच्छन्तः सन्ति। भवान् तेषां समीपं गत्वा कलाममहोदयेन सह स्वपुत्र्याः भावचित्रमेकं स्वीकारयतु। तस्य हस्ताङ्कनपत्रमपि तेन सह योजयित्वा एकं भित्तिफलकं कारयतु। यदा भवत्पुत्री ज्येष्ठा भविष्यति तदा सा एतस्य मौल्यं ज्ञास्यति। इतोऽधिकमौल्ययुक्तम् उपायनं येन केनापि पित्रा दातुं न शक्यते इति।